श्रीं क्लीं अमृतायै नमः ॐ श्रीं क्लीं अमरायै नमः ॐ श्रीं क्लीं इन्द्राणे वरदायै नमः ॐ श्रीं क्लीं इन्दीवरस्यायै नमः ॐ श्रीं क्लीं उरगेन्द्रयनायै नमः ॐ श्रीं क्लीं उत्कल्यै नमः ॐ श्रीं क्लीं काश्मीरवासिन्यै नमः ॐ श्रीं क्लीं कादम्बर्यै नमः ॐ श्रीं क्लीं कलपादायै नमः ॐ श्रीं क्लीं कुचमण्डलमण्डितायै नमः ॐ श्रीं क्लीं कौशिक्यै नमः ॐ श्रीं क्लीं कृतमालायै नमः ॐ श्रीं क्लीं कौशम्यै नमः ॐ श्रीं क्लीं शोकवर्धिन्यै नमः ॐ श्रीं क्लीं खड्गधरायै नमः ॐ श्रीं क्लीं खनये नमः ॐ श्रीं क्लीं खस्तायै नमः ॐ श्रीं क्लीं गीतायै नमः ॐ श्रीं क्लीं गीतप्रियायै नमः ॐ श्रीं क्लीं गीत्यै नमः ॐ श्रीं क्लीं गायत्र्यै नमः ॐ श्रीं क्लीं गौतम्यै नमः ॐ श्रीं क्लीं चित्राभरणभूषितायै नमः ॐ श्रीं क्लीं चारुधर्मवादिन्यै नमः ॐ श्रीं क्लीं चण्डायै नमः ॐ श्रीं क्लीं चण्डहत्यै नमः ॐ श्रीं क्लीं चण्डिकायै नमः ॐ श्रीं क्लीं गण्डक्यै नमः ॐ श्रीं क्लीं गोमत्यै नमः ॐ श्रीं क्लीं